ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಸ್ಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ವಿದ್ಯತೆ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ಮೃತ್ಯುಂಜಯಾಯ ರುದ್ರಾಯ ನೀಲಕಂಠಾಯ ಶಂಭವೇ ಅಮೃತೇಶಾಯ ಶರ್ವಾಯ ಮಹಾದೇವಾಯ ತೇ ನಮಃ. ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಪದಚ್ಛೇದಃ ಏವಂ ಭವೇತ್. ಮೃತ್ಯುಂಜಯಾಯ ಪರಸವರ್ಣಃ ಭವತಿ ತತ್ರ. ರುದ್ರಾಯ ನೀಲಕಂಠಾಯ ಶಂಭವೇ ಅಮೃತೇಶಾಯ ಅಮೃತ ಈಶಾಯ ಇತಿ ಗುಣಸಂಧಿಃ ಶರ್ವಾಯ ಮಹಾದೇವಾಯ ತೇ ನಮಃ. ಅರ್ಥಾನುಗುಣಂ ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಅನ್ವಯಂ ಪಶ್ಯಾಮಃ. ಮೃತ್ಯುಂಜಯಾಯ ರುದ್ರಾಯ ನೀಲಕಂಠಾಯ ಶಂಭವೇ ಅಮೃತೇಶಾಯ ಶರ್ವಾಯ ಮಹಾದೇವಾಯ ತೇ ನಮಃ ತಥೈವ ವಿದ್ಯತೆ. ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಸಾಮಾನ್ಯಂ ಸಂಸ್ಕೃತಾರ್ಥಂ ಜಾनीमः. ಅತ್ರ ಮಹಾದೇವಸ್ಯ ಶಂಕರಸ್ಯ ಪ್ರಾರ್ಥನಾ अस्ति. हे महादेव तुभ्यं नमः इति वयं प्रार्थनां कुर्मः. महादेवाय ते तुभ्यं नमः. सः महादेवः कीदृशः विद्यते इति एतानि पदानि अत्र सन्ति. कीदृशाय महादेवाय नमः? मृत्युंजयाय, यः मृत्युं जितवान् सः मृत्युंजयः भवति. अर्थात् यस्य समीपं वयं गच्छामः सः मृत्युनिवारणं कृत्वा अस्मान् अमृतत्वं प्रति नयति. अतः सः मृत्युंजयः विद्यते. पुनश्च रुद्राय, रोदयति इति रुद्रः, भक्तान् रोदयति अर्थात् जनान् अर्दयति इति जनार्दनः इति वदामः. तथैव यदा जनाः संपदा अथवा ऐश्वर्येण सुखेन च भगवन्तं विस्मरन्ति तदा सः कष्टादिकं दत्वा स्मारयति, अहमेव भवतां सुखस्य दुःखस्य च कारणमस्मि, मां न विस्मरन्तु इति सः कष्टादिकं दत्वा स्मारयति प्रीत्या एव. एवमेव नीलकंठाय, नीलः कंठः यस्य कंठः नीलः भवति, हालाहलस्य प्राशनात् तस्य कंठः नीलः अभवत्. तादृशाय नीलकंठाय अस्माकं कृते सुखं दातुं सः एव स्वयं हालाहलं विषं पीतवान्, अतः सः विषकण्ठः अस्ति. तादृशाय नमः. शंभवे नाम मंगलं करोति, शं भवति मंगलम् उत्पादयति, मंगले अस्ति सः, तादृशः शंभुः भवति. तस्मै शंभवे नमः. अमृतेशाय, अमृतस्य ईशः भवति, अमृतत्वस्य ईशः अस्ति सः अमृतेशः. यः मृत्युम् एव जितवान् तादृशः भवति अमृतेशः. तस्मै नमो नमः. पुनश्च शर्वाय, यः शर्वः भवति, सुखं यच्छति, मंगलकरः भवति, तादृशाय महादेवाय, महान् च असौ देवः भवति, तादृशः महादेवः शंभुः शंकरः अस्ति, मृत्युंजयः अस्ति. तस्मै नमो नमः इति एतस्य श्लोकस्य सामान्यः संस्कृतार्थः भवति. अयं श्लोकः अनुष्टुप् छन्दसि विद्यते. एकवारं गायाम. मृत्युंजयाय रुद्राय
नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय महादेवाय ते नमः। एतस्य श्लोकस्य अभ्यासं कुर्वन्तु। तावत्पर्यन्तं शुभमस्तु। अन्यमेकं श्लोकं स्वीकृत्य आगमिष्यामि। धन्यवादः।